अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानं च। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी। गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मदाकुलाम्। स्वतः स्वतः प्रशान्तोऽपि तदा कृताशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः पुनः ददो भवन्नामयुते सुते रतिम्। समृत्युकाले यमराज किङ्किरान् भयशङ्करास्त्रीन् विलक्षयन् भिया। पुरा मना पुरा मनाक्त्वत् स्मृतिवासना बलात् जुहावनारायण नामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गत त्वदीय नामाक्षरमात्र वैभवात्। पुरोभिपेतुर्भवदीय पार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्पाशय विकर्षतो भटान् विमुञ्चतेत्यारु रुधोर्बलादमी। निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः। न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो तत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता। यदग्रहीर्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनन् दहत्यगौगान् महिमास्य तादृशः। यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इति ऋतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते। भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति। स्वकीयभृत्यान् शिशिक्षदुच्चकैः तुच्छकैः सदेव वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधित सर्गविवृद्धिकामः। आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथ तां च वधूमसिक्नीम्। तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः। नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्त्ववृषिरनुग्रहमेव मेने। षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्र सोनुरथ तस्य स विश्वरूपः। त्वत्स्तोत्र वर्मितमजापयदिन्द्रमाजौ देव त्वदीय महिमा खलु सर्वचैत्रः। प्राक्षूरसेन विषये किल चित्रकेतुः
पुत्रग्रही नृपतिरङ्गिरस प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नीं सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत्थ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्व भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतो नृतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरत सोऽपि लक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलाय भवत्प्रणुन्नः नूनं स रौप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गिरमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसभ्रमस्त्वय मयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतं पदन्ते त्वत्सेवनेन दितिरिन्द्र वधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।